श्री सुब्रह्मण्य भुजंगम सदा बालरूपाभिविघ्ना त्रिहन्त्री महातन्दिवक्त्राभिपञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विदत्तां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि सार्धं न जानामि पद्यं न जानामि गद्यं सिदेका षडाच कृदिस्थो ददे मे मुगानि सरन्दे शिरश्चाभिचित्रम् मयूरादिरूढं महावाक्यकूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महादेवभावं महादेवपालं भजे लोकपालम् यदा सन्निधानं कदा मानवामे भवाम्बोधिभारं कदास्ते ददैव इति व्यञ्जयन् सिन्धि धीरेय आस्ते तमीडे पवित्रं पराशक्तिपुत्रम् यदास्ते तरङ्गालयं यान्दुदुङ्गाः तदैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तं गिरौ मन्निवासे नरायेधिरूढाः तदा पर्वते राजदेदेधिरूढाः इति वब्रुवन् कान्तशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाबोधिधीरे महापापचोरे मुनीन्द्रानुकूले सुगान्ताख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं करन्दं श्रयाम्यो गुहं तं वः स्वर्णकेके नृणां कामदेहे सुमत्तोमसञ्चिन्नमाणिक्यमञ्जे समुद्य सहस्रार्कदुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशं रणदंसके मञ्जुलेत्यन्दशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषड्वदो मे भवक्लेशदप्तः सदा मोददां स्कन्ददे पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वनत्किङ्गिनी मेखलाशोभमानां लसत्तेमपट्टेन विद्योदमानां कडिं पावये स्कन्ददे दीप्यमानाम् पुलिन्देशकन्या गणाभोगदुङ्ग स्तनालिङ्गनासक्त काश्मीररागं नमज्जाम्यकं तारकारे दवोरग स्वभक्तावने सर्वदा सानुरागम् विदौ क्लिप्तदण्डान् स्वलीदातृदाण्डान् निरस्ते भगन् सुण्डान् द्विजस्कालकण्डान् हरे खदेन्द्रादिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डां श्रेये बाहुदण्डान् सदा सारसा षण्मृगाङ्गा यदि स्युः समुद्यन्त एव स्थिरच्चिरत्ताच्चेत् समन्ताद् सदा पूर्णबिम्बा कलङ्गैश्च हीनाः ददा तन्मुखानां ब्रुवे स्कन्दसाम्यं स्फुरन्मन्दहासै सगंसाणि सञ्जत् कडाक्षावली भृङ्गलङ् सङ्गोज्ज्वलानि सुदास्यन्ति बिम्बाधराणि च सूनो दवालोकये षण्मुगाम्बोरुहानि विशालेषु कर्णान्ददीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु मयीषत्कडाक्षः सकृत्पादिदच्चेत् भवत्ते दयाशीलका नामहानिः सुदङ्गोद्भवो मेसि जीवेदि षड्दां जपन्मन्त्रमीशो मुदा जिक्रदेयान् जगत्प्रारभृत्यो जगन्नाथदेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः
स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसत्कण्डभागः कडौ पीतवासा करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वस्येदि सक्स्तान् प्रसार्यां ह्यवत्यादराचङ्करे माधुरङ्गात् समुद्बध्य दादं श्रयन्तं कुमारं हराक्लिष्टकान्तं भजे बालमूर्तिम् कुमारे ससूनो गुगस्कन्दसेना पदे शक्तिबाणे मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तातिहारिन् प्रबोधारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंख्ये विशेष्टे कबोत्करिवक्त्रे भयोत्कम्बिकात्रे प्रयाणोन्मुखे मय्यनादे ददानीं त्रिदं मे दयालो भवाग्रे गुहं त्वम् कृतान्तस्य दूरेषु षण्डेषु कोपात् दगच्छिन्ति बिन्दीति मां दर्शयश्चु मयूरं समारुह्य माभीदिति त्वं पुरच्चक्तिवाणिर्ममायागि शीघ्रम् प्रणम्य सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं समेहं ददानीं कृपाप्ते न कार्यकान्त न कार्यान्तकाले मनाकप्युपेक्षाः सहस्राण्डभोक्त्वा द्वयासूरनामा हदस्तारकसिंहवक्त्रच्च दैत्यः ममान्तर्हृदिस्थं मनक्लेशमेकं न हस्मि प्रभो किं करोमि क्वमामि अहं सर्वदा दुःखपारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लिप्तपादं ममादिं धृतं नाशयो मासु दत्वम् अभस्मारकुष्ठक्षयार्च प्रमेह ज्वरोन्मादगुल्मादिरोगामहान्तक पिशाचा च सर्वे भवत्पत्रभूतिं विलोक्य क्षणाधारकारे द्रवन्दे स्थितिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा दच्चरित्रं करेदस्य कृत्यं बभुस्तस्य भृद्यं गुहे सन्दुशीलीना ममाक्षये माशेषभावाः मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदासन्नि सर्वत्र देवाः नृणामन्त्यजानामभिस्वार्थदाने गुहाद्वैवमन्यं न जाने न जाने कलत्रं सुधा बन्धुवर्गप्रसुर्वा नरो वादनारी गृहे ये मदीयाः यदन्तो न मन्दस्तु बन्धो भवन्दं स्मरन्तश्च देशन्तु सर्वे कुमार मृगाभक्षिणोदं सकाये सदुष्टाः तदा व्याधयोपादकाये मदङ्गे भवच्चक्तिधिष्णाक्रभिन्नास्तु दूरे विनश्यन्तु देशो निदक्रौञ्जशैल जनित्रीपिता स्वपुत्रा भरातं सखेदेन किं देवसेनादिनाद अहं चादिबालो भवान् लोकनाथः समश्वापराधं समस्तं महेश नमक्केहिने सत्यदेचाभिरुदुप्यं नमच्चागदुप्यं नमः कुक्कुडाय नमच्चिन्दवे सिन्धुदेशाय दुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमन् जया भारदामन् जया मोगदीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जया शेषबन्धो जय त्वं सदा मुक्तिदासे जसूनो भुजङ्काख्यवृद्धेन क्लिप्तं स्तवं यः
पठेद्भक्तियुक्तो गुहं सप्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभे स्कन्दसायुज्यमन्दे नरः सः भुजङ्गाख्यवृद्धेन क्लित्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रमण्य सपुत्रान् कलत्रं धनं दीर्घमायुः लभे स्कन्दसायुज्यमन्दे नरः सः श्रीसुब्रह्मण्य भुजङ्गसहस्रं सम्पूर्णम्